예왕매수 땅예강사마양 바가와 사와태양 위하라티 제타와네 아나타벤디가사라메 아타고 안냐타라 데와타 아비칸타야라띠야 아비칸타완나케왈라카빵 제타와낭 오바세트와 예나 바가와테노파상카메 오파상카메트와 바가반탕 아비와데트와 예카만탕 아타세 예가만탕 티타코사 데와타 바가반탕 가타야 자바세 बहुदेवा मनुषा च मङ्गलानि अचिन्तयुम् आकङ्क्षमाना स्वत्थानं ब्रूहि मङ्गलमुत्तमम् असेवना च बालानां पण्डितानां च सेवना पूजा च पूजनीयानां एतं मङ्गलमुत्तमम् पतिरूपदेशवासो च पुब्बे च कतपुण्यता अत्तसम्मापनीति च एतां मङ्गलमुत्तमम् बाहुसाचां च शिपां च विनयो च सुशिक्षितो सुभाषिता च या वाचा एतां मङ्गलमुत्तमम् मातापितु उपत्थानं पुत्तदारस्य सङ्गहो अनाकुला च कम्मन्ता एतां मङ्गलमुत्तमम् दानं च धर्मचर्या च ज्ञातकानां च सङ्गहो अनवज्जानि कम्मानि एतां मङ्गलमुत्तमम् आरति विरति पापा मज्जपाना च संयमो अपमादो च धम्मेषु एतां मङ्गलमुत्तमम् गारवो च निवातो च सन्तुत्थि च कथान्युता कालेन धम्मश्रवणं एतां मङ्गलमुत्तमम् खन्ति च सोवच सता समनानां च दर्शनं कालेन धर्म साकच्चायेतां मङ्गलमुत्तमम् तपो च ब्रह्मचर्यां चार्य सच्चान दर्शनं निब्बान सच्चिकिरिया चायेतां मङ्गलमुत्तमम् हुत्थस्य लोकधम्मेहि चित्तं यस्सन कम्पति अशोकं विरजं क्षेमं एतं मङ्गलमुत्तमम् एतादृशानि कत्वान सबद्धमपराजिता सबद्धशोद्धिं गच्छन्ति तं तेषां मङ्गलमुत्तमं ते एतेन स च वज्रेण शोथिते होतु सर्वदा एतेन स च वज्रेण सर्वरोगो विनाशतु एतेन स च वज्रेण होतु ते जय मङ्गलम् साधु साधु साधु